भुवः विनयामि ओम स्वाहा विनायामि इति मंत्रेण केशान् विभागं कृत्वा वेणीं करोति। ओम भूर्भुवस्वार विनयामि इति मंत्रेण विधां करोति। ओम अयमूर्जा ततो वृक्षोर्जीवं फलिनी भव। ओम सोमो धेनुं सोमो अर्वन्तमानुं आसुं सोमो वीरं कर्मण्यं ददातु साधन्यं विदत्यं सभेयं पितृस्रवसंयुत यो सदा तस्मै। ओम आपो हिष्ठामयो भुवः तानऊर्जे दधातन महेरणाय चक्षसे योगशिवतमो रसः तस्य भाजयते हनः सतीरिव मातरः तस्मा अरङ्गमामवो यश्चक्षजाय जिन्वथ आपो जनयथा सनः। पूर्वोच्चारित एवं ग्रह गुणगण विशेषण विशिष्टायां एलहयां शुभपुण्यतिथौ सीमंत में न मम आयुष्मान कुमारस्य आयुष्यनामधेयस्य कुमारस्य उपनयन कर्मणि सांगता सिद्ध्यर्थं जातकर्म संस्कारं करिष्ये। तदंगत्वेन गणपत्यादि पूजां नान्दिमुखादि प्रार्थनं च करिष्ये। ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। महागणपतये नमः। दुर्गामाधवाभ्यां नमो नमः। सर्वोपचारान् ते नमस्कारान् समर्पयामि। गणेशेनाधिकाहेत बुद्ध्यो पूज्या तु षोडशः षोडशमातृभ्यो नमः। श्राद्धारम्भे गयां ध्यात्वा देवं गदाधनं स्वपितॄन् मनसा ध्यात्वा ततः श्राद्धं समाचरेत्। नान्दिशोभनाः सत्यवसुसंयुताः विश्वे देवाः नान्दिमुखाः प्रीयन्तां पितृपितामह प्रपितामहाः सपत्निकाः नान्दिमुखाः प्रीयन्तां मातामह प्रमातामह बुद्धप्रमातामहाः नान्दिमुखाः प्रीयन्ताम्। अष्टकुलनागेभ्यो नमः। आवाहित तत्तद्देवतेभ्यो नमो नमः। सर्वोपचारान् समर्पयामि।